अथ त्रयोदशोऽध्यायः ब्राह्मण उवाच दुरत्यये ध्वन्यजया निवेशितो रजस्तमः सत्त्वविभक्तकर्मदृक् स एष सार्थोऽर्थपरः परिभ्रमन् भवाटवीं याति न शर्म विन्दति यस्यामिमे षण्णरदेवदस्य वः सार्थं विलुम्पन्ति कुनायकं बलात् गोमायवो यत्र हरन्ति सार्थिकं प्रमत्तमाविश्य यथोरणं मृगाः प्रभूतवीरुत्रिण गुल्मगौहरे कठोरदंशैर्मशकैरुपद्रुतः क्वचित्तु गन्धर्वपुरं प्रपश्यति क्वचित् क्वचिच्चाशुरयोल्मुखग्रहम् निवासतो यद्रविणात्मबुद्धि स्ततस्ततो धावति भो अटव्याम् क्वचिच्च बात्योत्थितपांसुधूम्रा दिशो न जानाति रजस्वलाक्षः अदृश्यझिल्लीस्वनकर्णशूल उलूकवाग्भिर्व्यथितान्तरात्मा अपुण्यवृक्षाश्रयते क्षुधार्दितो मरीचितो यान्यभिधावति क्वचित् क्वचिद्वितोयाः सरितोऽभियाति परस्परं चालशते निरन्धः आसाद्यदावं क्वचिदग्नितप्तो निर्विद्यते क्वच यक्षैर्हृतासुः शूरैर्हृतस्वः क्वच निर्विण्णचेता शोचन् विमुह्यन्नुपयाति कश्मलम् क्वचिच्च गन्धर्वपुरं प्रविष्टः प्रमोदते निर्वृतवन्मुहूर्तम् चलन् क्वचित् कण्टकशर्करान्घ्रीर्नगारुरुक्षुर्विमना इवास्ते पदे पदेभ्यन्तरवह्निनार्दितः कौटुम्बिकः क्रुध्यति वैजनाय क्वचिन्निगीर्णो जगराहिना जनो नावैति किञ्चिद्विपिने पविद्धः दष्टः स्मशेते क्वच दन्दशूकै रन्धोऽन्धकूपे पतितस्तमिश्रे कर्हि स्मचित् क्षुद्ररसान् विचिन्वन् स्तन्मक्षिकाभिर्व्यथितो विमानः तत्रातिकृच्छ्रात् प्रतिलब्धमानो बलाद्विलुम्पन्त्यथ तं ततोऽन्ये क्वचिच्च शीतातपवातवर्ष प्रतिक्रियां कर्तुमनीष आस्ते क्वचिन्मिथो विपणन् यच्च किञ्चिद् विद्वेषमृच्छत्युत वित्तशाठ्यात् क्वचित् क्वचित् क्षीणधनस्तु तस्मिन् शय्यासनस्थानविहारहीनः याचन्परादप्रतिलब्धकामः पारक्यदृष्टिर्लभते वमानम् अन्योन्यवित्तव्यतिषङ्गवृद्ध वैरानुबन्धो विवहन्मिथश्च अध्वन्यमुष्मिन्नुरुकृच्छ वित्त बाधोपसर्गैर्विहरन् विपन्नः
तांस्तान् विपन्नान् सहि तत्र तत्र विहाय जातं परिगृह्य सार्थः आवर्ततेऽद्यापि न कश्चिदत्र वीराध्वनः पारमुपैति योगम् मनस्विनो निर्जितदिग्गजेन्द्र ममेति सर्वे भुवि बद्धवैराः मृधेशैरन्न तु तद्व्रजन्ति यन्यस्तदण्डो गतवैरोभियादि प्रसज्जति क्वापि लता भुजाश्रय स्तदाश्रयाव्यक्तपदद्विजस्पृहः क्वचित् कदाचिद्धरि चक्रतस्त्रसन् सख्यं विधत्ते बककङ्कगृध्रैः तैर्वञ्चितो हंसकुलं समाविशन् नरोचयन् शीलमुपैति वानरान् तज्जातिरासेन सुनिर्वृतेन्द्रियः परस्परोद्वीक्षण विस्मृतावधि द्रुमेषु रंस्यन् सुतदारवत्सलो व्यवाय दीनो विवशः स्वबन्धने क्वचित् प्रमादाद् गिरिकन्दरे पतन् बल्लीं गृहीत्वा गजभीत आस्थितः अतः कथञ्चित् स विमुक्त आपदः पुनश्च सार्थं प्रविशत्यरिन्दमा अध्वन्यमुष्मिन्न जया निवेशितो भ्रमञ्जनोऽद्यापि न वेद कश्चन रहुगणत्वमपि ह्यध्वनोऽस्य सन्न्यस्तदण्डः कृतभूतमैत्रः असज्जितात्मा हरिसेवयाशितम् ज्ञानासिमादाय तरातिपारम् राजोवाच अहो नृजन्माखिलजन्मशोभनम् किं जन्म विश्वपरैरप्यमुष्मिन् न यद्धृशी केश यशः कृतात्मनाम् महात्मनाम्ब प्रचुरः समागमः नैह्यद्भुतं त्वच्चरणाब्जरेणुभिर्हतां हसो भक्तिरधोक्षजे मला मौहूर्तिकाद्यस्य समागमाच्च मे दुस्तर्कमूलोपहतो विवेकः नमो महद्भ्योऽस्तु नमः शिशुभ्यो नमो युवभ्यो नम आबटुभ्यः ये ब्राह्मणा गामवधूतलिङ्गाश्चरन्ति तेभ्यः शिवमस्तु राज्ञाम् श्रीशुक उवाच इत्येवमुत्तरा मातः स वै ब्रह्मर्षिसुतः सिन्धुपतय आत्मसतत्त्वम् विगणयतः परानुभावः परमकारुणिकतयोपदिश्य रहुगणेन सकरुणमभिवन्दितचरण आपूर्णार्णव इव निभृतकरणोर्म्याशयो धरणिमिमां विचचार सौवीरपतिरपि सुजनसमवगत परमात्मसतत्त्व आत्मन्यविद्याध्यारोपितां च देहात्ममतिं विससर्ज एवं हि नृप भगवदाश्रिताश्रितानुभावः राजोवाच यो ह वा इह बहुविदा महाभागवत
त्वया विहितः परोक्षेण वचसा जीवलोक भवाद्ध्वा स ह्यार्य मनीषया कल्पित विषयो नाञ्जसाभ्युत्पन्न लोकसमधिगमः अथ तदेवैतद्दुरभगमम् समवेतानुकल्पेन निर्दिश्यतामिति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे त्रयोदशोऽध्यायः।